सरलमधुकृद्वृन्दे बृन्दावनेथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसखो देव श्रीमन् विचेरितधारयन् गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुना तीरे गोवर्धनाचलमूर्धसु ललितमुरळीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितं तमथ चरणे बिभ्रद्विभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपितः क्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्णक्षोणीरुह क्षतकानने दिवि परिमिलद्वृन्दाः बृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन्योर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति दनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतं क्षितिधरगरोच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्याः कोट्या तदा तु भवान् विभो खलजनभिदा चुञ्चुः चञ्चो प्रगृह्य ददारतं सपदि सहजां सन्द्रष्टुं वा मृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो बृन्दं बृन्दावनात् गृहमय्यथा ललितमुरळीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारात् आरूढमोदमुदीक्षितः जनितजननीनन्दानन्दः समीरणमन्दिरप्रथितवसते शौरे दूरीकुरुष्व ममामयान्।